सदा बालरूपापि विघ्नाद्रिहन्त्री महादेवक्त्रापि पञ्चास्यमान्या विधीन्द्रादिमृग्या गणेशाभिधा मे विधत्तां श्रियं कापि कल्याणमूर्ति न जानामि शब्दं न जानामि चार्थं न जानामि पद्यं न जानामि गद्यं चिदेका षडास्याहृदि द्योतते मे मुखान्निस्सरन्ते गिरचापि चित्रम् मयूराधिरूढं महावाक्यगूडं, मनोहारिदेहं महच्चित्तगेहम् महीदेवदेवं महावेदभावं, महादेवबालं भजे लोकपालम् यदा सन्निधानं भवाम् बोधिपारं गदास्ते तदैव इदिव्यं दिव्यञ्जयन् सिन्धुतीरे य अस्ति पवित्रं पराशक्तिपुत्रम् यथाब्धे तरङ्गालयं यान्ति तुङ्गा तथैव पदः सन्निधौ सेवता मे दिवोर्मिपङ्क्तिर्नृणां दर्शयन्तं सदा भावये हृत्सरोजे गुहन्तम् गिरौ मन्निवासे नरायेधिरूठस्तदा पर्वदे सर्वथा ते भ्रुवन् गन्धशैलाधिरूढा स देवो मुदे मे सदा षण्मुखोऽस्तु महाम्बोधितीरे महापापचोरे मुनीन्द्रानुकूले सुगन्धाख्यशैले गुहायां वसन्तं स्वभासा लसन्तं जनार्तिं हरन्तं श्रयामोगुहन्तम् लसत्स्वर्णगेहे नृणां कामदोहे सुमस्तोमसं चन्नमाणिक्यमञ्चे समुद्यत्सहस्रार्कतुल्यप्रकाशं सदा भावये कार्तिकेयं सुरेशम् रणधंसके मञ्जुलेऽत्यन्तशोणे मनोहारि लावण्यपीयूषपूर्णे मनषट्पदो मे भवक्लेशतप् सदा मोददां स्कन्दते पादपत्मे सुवर्णाफ दिव्याम्बरैर्भासमानं क्वणत्किङ्गिणी मेखलाशोभमानं लसत् हेमपट्टेन विद्योतमानां तडिं पावये स्कन्दते दीप्यमाना पुलिन्देशकन्याखनभोगतुङ्गस्तनालिङ्गनासक्तकाश्मीररागं नमस्याम्यघं तारकारे तवोर स्वभक्तावने सर्वदा सानुरागम् विधौ स्वलीलादृताण्ठान् निरस्ते फशुण्ठान् तुशल्कालदण्ठान् हितेन्द्रारिषण्ठान् जगत्राणशुण्ठान् सदा ते प्रजण्ठान् श्रये बाहुदण्ठान् सदा शारदाशन्मृगाङ्कायति स्युः समुद्यन्तये चेत् समन्तात् सदा च हीना स्तदा त्वन्मुखानां ब्रुवेस्कन्दसाम्यम् स्फुरन्मन्दहासैः सहंसानि चञ्चत् कडाक्षावलीभृङ्गसङ्गोज्ज्वलानि सुधास्यन्दिबिम्बाधराणि शसूनु तवा लोकये षण्मुखाम्भोरुहाणि विशालेषु कर्णान्तदीर्घेष्वजस्रं दयास्यन्ति श्रु त्वादशस्वीक्षणेषु मयिषत्कडाक्षः सहृत्पादित चेत् भवेत्ते दयाशीलका नाम सुतां गोत्भवो मेसि जीवेदिशोठा जपन्मन्त्रमीशो मुदा जिघ्रतेयान् जगत्फारभृद्भ्यो जगन्नाथ तेभ्य नमो मस्तकेभ्य स्फुररत्नकेयूरहाराभिरामाचलत्कुण्डलश्रीलसद्गण्ढभाग कडौ पीतवासा करे चारुशक्ती पुरस्तान्ममास्तां पुरारेस्तनूज इहा वत्सेदि वत्सेतिहस्तौ प्रसार्य ह्वयात्यादराचङ्करे समुत्पत्य समुत्पत्यतातं श्रयन्तं कुमारं हराश्लिष्टगात्रं भजे बालमूर्तिम् कुमारेशसूनो गुहस्कन्दसेनापदे शक्तिपाणे मयूराधिरूढ पुलिन्दात्मजाकान्तभक्तार्तिहारिन् प्रभो तारकारे सदा रक्ष मां त्वम् प्रशान्तेन्द्रिये नष्टसज्ञे विज्येष्ठे कफोत्कारिवक्त्रे भयोत्कम्भित्रे प्रयाणोन्मुखे मय्यनाथे तदानीं द्रुतं मे दयालो भव कृदान्तस्य दूतेषु चण्डेषु कोपाद्देहच्चिण्डिभिण्डीति मां तर्जयत्सु मयूरं समारुह्यमाभैरिदि त्वं पुरःशक्तिपाणिर्ममायाहि शीघ्रम् प्रणम्या सकृत्पादयोस्ते पतित्वा प्रसाद्य प्रभो प्रार्थयेनेकवारं न वक्तुं क्षमोहं तदानी कृपाब्धे न कार्यन्तकाले मनागव्युपेक्षा सहस्राण्ठभोक्ता त्वया शूर्यनामा हतस्तारकसिंहवक्त्र च दैत्या ममान्तर्हृतिस्थं मनक्लेशमेकं नहंसिप्रभो किं करोमि क्वयामि अहं सर्वदा दुःखभारावसन्नो भवान् दीनबिन्दुस्त्वदन्यं न भवद्भक्तिरोधं सदा क्लृप्तबाधं ममाधिं द्रुतं नाशयो मा सुतत्वम् अपस्मारकुष्टक्षयार्षप्रमेहचरोन्मादगुन्मादि योगामहान्त पिशाचाच्च सर्वे भवत्पत्रभूतं विलोक्यक्षणातारकारे द्रवन्दे दृशिस्कन्दमूर्तिश्रुतौ स्कन्दकीर्तिर्मुखे मे पवित्रं। सदा तच्चरित्रं करे तस्य कृत्यं वपुस्तस्य भृत्यं गुहे सन्तुलिना ममाशेषभाव मुनीना मुदाहो नृणां भक्तिभाजामभीष्टप्रदा सन्ति सर्वत्र देवा नृणामन्त्यजानामभि स्वार्थदाने गुहादेवमन्यं न जाने न जाने कलत्रं सुदाबिन्धुवर्गपशुर्वा नरो वाथ नारी गृहे ये मदीया यजन्ते न मन्तस्तुवन्दो भवन्तम् स्मरचन्दये सन्तु सर्वे कुमारा मृगापक्षिणोदंशकाये चतुष्टा तथा व्याथयो बाथकाये मदङ्गे भवच्छक्तिष्णाग्रभिन्ना सुदूरे विनश्यन्तु ते चूर्णितक्रौञ्चशैला जनित्री पिता च स्वपुत्रापराथं सहेतेन किं देवसेनाधिनाथ अहं चादिबालो भवान् लोकतात क्षमस्वापराथं समस्तं महेश नमके गिने शक्तये तु भ्यं नमच्चागतुभ्यं नम कुक्कुडाय नमसिन्धवे सिन्धुदेशाय तुभ्यं नमस्कन्दमूर्ते पुनस्ते नमोऽस्तु जयानन्दभूमन् जया पारथामन् जया जयानन्दमूर्ते जयानन्दसिन्धो जयाशेषबन्थो जय त्वं सदा युक्तिदानेशसूनो भुजङ्गाख्यवृत्तेन कुलुप्तं स्तवं य पडेद्भक्तियुक्तो गुहं सम्प्रणम्य कलत्रं धनं दीर्घमायूर्लभे स्कन्दसायुज्य च मर्त्य